नमो नमः। भारतस्य संविधानम् उद्देशिका। वयं भारतस्य जनाः भारतं सम्पूर्णप्रभुत्वसम्पन्नं समाजवादिनं सम्प्रदायश्रेष्ठं लोकतन्त्रात्मकं गणराज्यं विधातुं तस्य समस्तान् नागरिकान् च सामाजिकम् आर्थिकं राजनीतिकं च न्यायं विचारस्य अभिव्यक्ते आस्थाय धर्मस्य उपासनायाश्च स्वतन्त्रतां प्रतिष्ठायाम् अवसरस्य च समतां प्रापयितुं तेषु सर्वेषु च व्यक्तिगौरवस्य राष्ट्रस्य एकतायाः अखण्डतायाश्च निश्चयिकां बन्धुतां वर्धयितुं कृतदृढं सङ्कल्पाः अस्याम् अस्मदीयायां संविधानसभायाम् अद्य गृह्यते न चत्वारिंशत् अधिकं नवदशशतं तमे वर्षे नवम्बर् मासस्य षड्विंशतिः तमे दिनाङ्के षडधिकं द्विसहस्रतमे विक्रम संवत्सरे मार्गशीर्षे शुक्लपक्षे सप्तम्यां तिथौ एतेन इदं संविधानम् अङ्गीकृतम् अधिनियमितम् आत्मार्थं च कुर्मः। धन्यवादः।